नमस्काराः। स्वागतम् अत्र भवतां समेषाम् ई-संस्कृतपाठशालायाम्। अहमस्मि ललितकुमारत्रिपाठी, राष्ट्रीयसंस्कृतसंस्थानस्य इलाहाबादस्थिते गङ्गानाथझा-परिसरे व्याकरणविभागे आचार्यः। अद्य वयं वैयाकरणसिद्धान्तकौमुद्याः कारकप्रकरणम् आश्रित्य अष्टमं पाठं पठिष्यामः। अस्य पाठस्य पाठ्यांशः वर्तते षष्ठी परिशिष्टं सप्तमी विभक्तिश्च। अस्मिन् पाठे अस्माभिः षष्ठी विभक्तेः अवशिष्टः भागः अध्येष्यते, पुनश्च सप्तमी विभक्तेः अध्ययनं विधास्यते। तत्र षष्ठी परिशिष्टे अस्माभिः सर्वतः प्रथमं न लोकाव्ययनिष्ठा खलर्थतॄणाम् इति सूत्रं पठिष्यते। ततः परमस्माभिः कमेरनिषेधः द्विषः चतुर्वा इति वार्तिकद्वयम् अध्येष्यते। तस्मात् परम् अस्माभिः अकेनोर्भविष्यदाधर्मण्ययोः कृत्यानां कर्तरि वा तुल्यार्थैरतुलोपमाभ्यां तृतीयान्यतरस्यां चतुर्थी चाशुष्यायुष्यमद्रभद्रकुशलसुखार्थहितैः इति सूत्राणि अध्येष्यन्ते। षष्ठी परिशिष्टस्य अध्ययनात् परम् अस्माभिः सप्तमी विभक्तिः अध्येष्यते। सप्तमी विभक्तौ तावत् अस्माभिः सप्तम्याः प्रथमं सूत्रं तावत् आधारोऽधिकरणं, पुनश्च सप्तम्यधिकरणे च इति सूत्राणि अधीत्य अत्र स्थितानि वार्तिकानि अध्येष्यन्ते। तत्र तस्य इन विषयस्य कर्मण्युपसंख्यानं साध्वसाधुप्रयोगे च निमित्तात् कर्मयोगे इति वार्तिकानि अस्माभिः पठिष्यन्ते। पुनश्च यस्य च भावेन भावलक्षणं षष्ठी चानादरे इति सूत्रद्वयम् अधीत्य अस्माभिः सप्तमी विधायकानि अन्यानि सूत्राणि अध्येष्यन्ते। यथा स्वामीश्वराधिपतिदायादसाक्षिप्रतिभूप्रसूतैश्च आयुक्तकुशलाभ्यां च सेवायां यतश्च निर्धारणं पञ्चमी विभक्ते साधुनिपुणाभ्याम् अर्चायां सप्तम्यप्रत्यये विभाषा क्री। सम्प्रति वयम् इदं सूत्रं पठामः। न लोकाव्ययनिष्ठा खलर्थतॄणाम् येषां प्रयोगे षष्ठी न स्यात्। द्विपदम् इदं सूत्रं न इति अव्ययं लोकाव्ययनिष्ठा खलर्थतॄणाम् इति षष्ठी बहुवचनान्तं। खलः अर्थः खलर्थः, खलर्थ एव अर्थः येषां ते खलर्थाः। बहुव्रीहि समासः। लश्च उश्च उकश्च अव्ययं च निष्ठा च खलर्थश्च तृञ्च इति लोकाव्ययनिष्ठा खलर्थतृणः तेषां लोकाव्ययनिष्ठा खलर्थतॄणाम् इतरेतरयोगद्वन्द्वसमासः। षष्ठी अनभिहिते इति अनुवर्तेते। ल इत्यनेन लादेशानां शत्रिसानचौ कानच क्वसु किकिनौ इति प्रत्ययानां ग्रहणं भवति। अत्र तृन् इति प्रत्याहारे लटः शत्रिसानजावप्रथमा समानाधिकरणे इति सूत्रस्य त्रि इत्यारभ्य तृन् इति सूत्रस्य नकारं यावत् समागतानां शानन् चानश शत्रि तृन् इति प्रत्ययानां ग्रहणं भवति। इत्थं च लादेशानाम् उप्रत्ययस्य उक्प्रत्ययस्य अव्ययस्य निष्ठायाः खलर्थप्रत्ययानां तृन् प्रत्याहारान्तर्गतानां शानन् चानश शत्रि तृन् इति प्रत्ययानां च योगे कर्तृकर्मणोः कृति इति सूत्रेण प्राप्ताया षष्ठी सा न भवति इति सूत्रार्थः सम्पद्यते। लादेशः यथा कुर्वन् कुर्वाणो वा सृष्टिं हरिः उ हरिं दिदृक्षुः हरिम् अलङ्करिष्णुः उक् दैत्यान् घातुकः हरिः। अव्ययं जगत् सृष्ट्वा सुखं कर्तुं निष्ठा विष्णुना हता दैत्याः दैत्यान् हतवान् विष्णुः। खलर्थाः ईषत्करः प्रपञ्चः हरिणा। तृन् इति प्रत्याहारे शानन् इत्यस्य उदाहरणं
सोमं पवमानः। चानश् इत्यस्य उदाहरणम् आत्मानं मण्डयमानः। क्षत्रि इत्यस्य उदाहरणं वेदम् अधीयन्। तृण इत्यस्य उदाहरणं कर्ता लोकान्। अत्र वार्तिकं कमेरनिषेधः कम धातुना सह षष्ठ्याः निषेधः न भवति यथा लक्ष्म्याः कामुकः हरिः। पुनश्च वार्तिकं द्विषः शतुर्वा शत्रन्त दिश धातोः प्रयोगे षष्ठी वा निषिध्यते। मुरस्य मुरं वा द्विषन् इति उदाहरणं विशेषः। अनेन सूत्रेण सर्वत्र कारकषष्ठ्याः प्रतिषेधः एव क्रियते न तु शेषषष्ठ्याः। अतः ब्राह्मणस्य कुर्वन् नरकस्य जिष्णुः इत्यत्र सम्बन्धमात्रविवक्षायां षष्ठी विभक्तिः भवत्येव। सम्प्रति सूत्रम् अकेनोर्भविष्यद् आधमरण्ययोः भविष्यत्यकस्य भविष्यद् आधमरण्यार्थेनश्च योगे षष्ठी न स्यात्। सतः पालको अवतरति व्रजं गामी शतं दायी। द्विपदमिदं सूत्रम् अकेनोः इति षष्ठी द्विवचनान्तं भविष्यद् आधमरण्ययोः इति सप्तमी द्विवचनान्तम् अकश्च इंच इति अकेनौ तयोः अकेनोः इतरेतरयोगद्वन्द्वसमासः। भविष्यच्च आधमरण्यञ्च भविष्यद् आधमरण्ये तयोः भविष्यद् आधमरण्ययोः अनभिहिते इति अधिक्रियते न षष्ठी इति अनुवर्तते। सम्प्रति सूत्रं कृत्यानां कर्तरि वा षष्ठी वा स्यात् मया मम वा सेव्यो हरिः। त्रिपदमिदं विधिसूत्रं कृत्यानामिति षष्ठी बहुवचनान्तं कर्तरि इति सप्तम्येकवचनान्तं वा इति अव्ययं षष्ठी अनभिहिते इति अनुवर्तेते। कृत्यप्रत्ययानां योगे अनभिहिते कर्तरि विकल्पेन षष्ठी विभक्तिः भवति। कृत्प्रत्ययेषु एव कृत्याः इत्यधिकारे विहिताः कृत्यप्रत्ययाः तव्य तव्यत अनीयर यत् क्यप् ण्यत् केलिमर् इति वर्तन्ते। कर्तृकर्मणोः कृति इति नित्यं प्राप्ते विकल्पोऽयं यथा मया मम वा सेव्यः हरिः। कर्तरि इति किं गेयो माणवकः साम्नां भव्यगेय इति कर्तरि यद्विधानात् अनभिहितं कर्म। सूत्रे कर्तरि इत्यस्य पदस्य दानेन गेयः माणवकः साम्नाम् इत्यत्र कर्मणि षष्ठी न विकल्प्यते। अत्र भव्यगेय इति सूत्रेण कर्तरि यत् प्रत्यये कर्मणः अनुक्तत्वात् कर्तृकर्मणोः कृति इति सूत्रेण कर्मणि षष्ठी। नेतव्या व्रजं गावः कृष्णेन इत्यत्र कृत्यसंज्ञकतव्यप्रत्यययोगात् उभयप्राप्तौ कर्मणि इति बाधित्वा कृष्णात् षष्ठी विकल्पः स्यात्। व्रजात् तु कर्तृकर्मणोः कृति इति नित्यं षष्ठी स्यात्। अतः मूले उक्तम् अत्र योगो विभज्यते। कृत्यानाम् उभयप्राप्तौ इति न इति च अनुवर्तते। तेन नेतव्या व्रजङ्गावः कृष्णेन ततः कर्तरि वा उक्तोऽर्थः। सम्प्रति सूत्रं तुल्यार्थैः अतुलोपमाभ्यां तृतीयान्यतरस्यां तुल्यार्थैर्योगे तृतीया वा स्यात् पक्षे षष्ठी। तुल्यः सदृशः समो वा कृष्णस्य कृष्णेन वा अतुलोपमाभ्यां किं तुला उपमा वा कृष्णस्य नास्ति। चतुष्पदमिदं विधिसूत्रं तुल्यार्थैः इति तृतीया बहुवचनान्तम् अतुलोपमाभ्यामिति तृतीया द्विवचनान्तं तृतीया इति प्रथमैकवचनान्तम् अन्यतरस्याम् इति अव्ययम्। तुल्यः अर्थः येषां ते तुल्यार्थाः तैः तुल्यार्थैः बहुव्रीहिः समासः। तुला च उपमा च तुलोपमे न तुलोपमे अतुलोपमे ताभ्याम् अतुलोपमाभ्यां द्वन्द्वगर्भः नैतत्पुरुषसमासः। षष्ठी शेषे इति अनुवर्तते। तुल्यार्थकैः शब्दैः योगे शेषत्वेन विवक्षिते विकल्पेन तृतीया विभक्तिः भवति। तुलोपमा शब्दौ वर्जयित्वा पक्षे षष्ठी विभक्तिः अपि भवति इति सूत्रार्थः। यथा तुल्यः सदृशः समः वा कृष्णस्य कृष्णेन वा। तुला उपमा शब्दस्य प्रयोगे तु तृतीया नैव विधीयते। तेन
तुला उपमा वा कृष्णस्य नास्ति इति वाक्ये तृतीया न भवति। सम्प्रति सूत्रं वर्तते चतुर्थी चाशिष्यायुष्यमद्रभद्रकुशलसुखार्थहितैः एतदर्थैर्योगे चतुर्थी वा स्यात्। पक्षे षष्ठी आयुष्यं चिरञ्जीवितं कृष्णाय कृष्णस्य वा भूयात्। एवं मद्रं भद्रं कुशलं निरामयं सुखं शम अर्थः प्रयोजनं हितं पथ्यं वा भूयात्। आशिषिकीं देवदत्तस्य आयुष्यमस्ति। व्याख्यानात् सर्वत्र अर्थग्रहणं मद्रभद्रयोः पर्यायत्वात् अन्यतरो न पठनीयः। चतुष्पदमिदं विधिसूत्रम् आशीर्वादार्थे गम्यमाने आयुष्य मद्र भद्र कुशल सुख हर्थ हित शब्दानां योगे तदर्थकानां च योगे शेषे विकल्पेन चतुर्थी विभक्तिः भवति इति सूत्रार्थः सम्पद्यते। पक्षे षष्ठी यथा आयुष्यं चिरञ्जीवितं कृष्णाय कृष्णस्य वा भूयात्। एवमेव मद्रं भद्रं कुशलं निरामयं शम अर्थः प्रयोजनं हितं पथ्यं वा कृष्णाय कृष्णस्य वा भूयात्। मद्रादिशब्दानामपि आशीर्वादार्थकत्वात् तेषां योगे विकल्पेन चतुर्थी। पक्षे षष्ठी देवदत्तस्य आयुष्यम् अस्ति, अत्र आशीर्वादार्थः नास्ति, अतः चतुर्थी न भवति। इदानीं यावत् अस्माभिः षष्ठीविभक्तेः परिशिष्टः भागः पठितः। सम्प्रति वयं सप्तमीविभक्तिं पठामः। सप्तमीविभक्तिरपि कारकसप्तमी कारकभिन्नसप्तमीरूपेण द्विधा भवति। प्रथमं वयं कारकसप्तमीं पठामः। तत्र प्रथमं सूत्रं वर्तते आधारोऽधिकरणं। कर्तृकर्मद्वारा तन्निष्ठक्रियायाः आधारः कारकम् अधिकरणसंज्ञः स्यात्। द्विपदमिदं संज्ञासूत्रम् आधारः इति प्रथमैकवचनान्तम् अधिकरणम् इति प्रथमैकवचनान्तम् कारके इति अधिक्रियते। आध्रियते अस्मिन्निति आधारः अधिकरणे घञ्। कस्य आधारः इति जिज्ञासायां कारकाधिकारात् उपस्थितत्वात् क्रियायाः आधारः लभ्यते। साक्षात् क्रियायाः आधारस्य तु परत्वात् कर्तृसंज्ञा भवति। अतः अत्र कर्तृकर्मद्वारा आधारः ग्राह्यः। अतः कर्तृकर्मद्वारा तन्निष्ठक्रियायाः आधारः अधिकरणसंज्ञः भवति इति सूत्रार्थः सम्पद्यते। सप्तम्यधिकरणे च अधिकरणे सप्तमी स्यात्। चकारात् दूरान्तिकार्थेभ्यः औपश्लेषिको वैषयिको अभिव्यापकश्चेत्याधारस्त्रिधा। कटे आस्ते स्थाल्यां पचति मोक्षे इच्छास्ति सर्वस्मिन् आत्मास्ति। त्रिपदमिदं विधिसूत्रम् अनभिहिते अधिकरणे सप्तमी विभक्तिः भवति। चकारात् दूरान्तिकार्थेभ्यश्चापि सप्तमी भवति इत्यर्थः प्रतिफलति। औपश्लेषिकः वैषयिकः अभिव्यापकश्चेति भेदेन आधारः त्रिधा। उपश्लेषः संयोगादिसम्बन्धः तत्प्रयोज्यः आधारः औपश्लेषिकः आधारः भवति। यथा कटे आस्ते स्थाल्यां पचति। कटे आस्ते इत्यत्र कर्तृद्वारा कटः उपवेशनक्रियायाः आधारः भवति। अत्र आसनक्रिया साक्षात् कर्तरि वर्तते। उपवेशनक्रियाकर्तुः देवदत्तस्य कटेन सह संयोगः सम्बन्धः। स्थाल्यां पचति इत्यत्र तण्डुलाः फलात्मिकायाः पाकक्रियायाः साक्षात् आधारभूताः। अतः कर्मद्वारा स्थाली पाकक्रियायाः आधारः भवति। सप्तम्यधिकरणे च इति सूत्रे चकारोऽपि वर्तते। चकारेण दूरान्तिकार्थेभ्यः अपि सप्तमी भवति। तथा चोक्तं मूले चकारात् दूरान्तिकार्थेभ्यः वनस्य दूरे अन्तिके वा। दूरान्तिकार्थेभ्यः इति विभक्तित्रयेण सह चतस्रोऽत्र विभक्तयः फलिताः। अयं भावः पूर्वसूत्रं तावद् दूरान्तिकार्थेभ्यः द्वितीया च इत्यस्ति। तेन सूत्रेण दूरान्तिकार्थेभ्यः द्वितीया पंचमी तृतीया विभक्तयः विधीयन्ते। सप्तम्यधिकरणे च इति सूत्रे चकारात् सप्तमी अपि विधीयते। अतः दूरान्तिकार्थेभ्यः चतस्रः
विभक्तयः फलिताः भवन्ति। द्वितीया, पंचमी, तृतीया, सप्तमी च। तथा च ग्रामस्य दूरं, ग्रामस्य दूरेण, ग्रामस्य दूरात्, ग्रामस्य दूरे इति उदाहरणानि भवन्ति। अत्र वार्तिकं तस्य इन विषयस्य कर्मणि उपसंख्यानम् अधीति व्याकरणे अधीतम् अनेनेति विग्रहे इष्टादिभ्यश्च इति कर्तरि इनिः। इन विषयस्य इत्यत्र द्विधा समासः कर्तुं शक्यते। इन्नन्तः शब्दो विषयः वर्तनभूमिः यस्य तान्तस्य तस्य इत्यर्थः, अथवा इनो विषयः इति षष्ठी समासः। विषयशब्देन प्रकृतिः विवक्षिता। इन प्रत्ययस्य यः विषयः अक्तान्तः तस्य कर्मणि षष्ठी भवति इति वार्तिकार्थः सम्पद्यते। अधीति व्याकरणे इति उदाहरणं भावक्तान्तात् अधीतशब्दात् कर्तरि इनि प्रत्यये कृते अधीति इति सिद्ध्यति। अधीतवान् इति हि तस्यार्थः। अनन्तरं किम् अधीतवान् इति कर्मविशेषजिज्ञासायां व्याकरणम् इति अध्ययने कर्मत्वेन अन्वेति। इदं कर्म न केनापि अभिहितम्। अत्र अनभिहिते कर्मणि द्वितीयायां प्राप्तायाम् अनेन वार्तिकेन सप्तमी विधीयते। साध्वसाधुप्रयोगे च साधुः कृष्णो मातरि असाधुर्मातुले, साधु असाधुशब्दयोः प्रयोगे सप्तमी विभक्तिः भवति इति वार्तिकार्थः। कृष्णः मातरि साधुः, कृष्णः मातुले असाधुः इति उदाहरणम्। एवमेव निमित्तात् कर्मयोगे इति वार्तिकम्। निमित्तमिहि फलं योगः संयोगसमवायात्मकः। चर्मणि द्विपिनं हन्ति, दन्तयोर्हन्ति कुञ्जरं, केशेषु चमरीं हन्ति, सीम्नि पुष्कलको हतः इति भाष्यम्। हेतुतृतीया अत्र प्राप्ता। सीमा अण्डकोशः, पुष्कलको गन्धमृगः। योगविशेषे किं वेतनेन धान्यं लुनाति। अत्र निमित्तशब्दस्य अर्थः फलं। योगः संयोगसमवायात्मकः सम्बन्धः। कर्मयोगे फलात्मकहेतुवाचकात् शब्दात् सप्तमी विभक्तिः भवति इति वार्तिकार्थः फलति। फलार्थमेव क्रियायां प्रवृत्तिः, अतः फलमपि क्रियायां प्रवृत्तौ हेतुः भवति इति बोध्यम्। उदाहरणं यथा चर्मणि द्विपिनं हन्ति, दन्तयोर्हन्ति कुञ्जरं, केशेषु चमरीं हन्ति, सीम्नि पुष्कलको हतः। चर्मणि द्विपिनं हन्ति इत्यस्य अर्थः चर्मार्थं व्याघ्रं हन्ति। इदं चर्म हननस्य फलमपि वर्तते, हेतुरपि वर्तते। अत्र हेतौ इति तृतीया, अथ च तादर्थे चतुर्थी इति उभे विभक्ति प्राप्ते। अत्र द्विपीरूपकर्मणा चर्मणः समवायः सम्बन्धः वर्तते। अवयव अवयविनोः समवायः इति सिद्धान्तात्। दन्तयोः हन्ति कुञ्जरं, दन्तार्थं गजं हन्ति इत्यर्थः। अत्र कुञ्जरेण कर्मणा दन्तयोः समवायः सम्बन्धः वर्तते। केशेषु चमरीं हन्ति, केशार्थं चमरी मृगविशेषं हन्ति इत्यर्थः। सीम्नि पुष्कलको हतः। अत्र सीमा इत्यस्य अर्थः अण्डकोशः, पुष्कलकः गन्धमृगः, अण्डकोशाय गन्धमृगो हतः इत्यर्थः। कर्मणा फलरूपहेतोः संयोगसमवायरूपयोगविशेषे सत्येव सप्तमी विभक्तिः भवति। वेतनेन धान्यं लुनाति इत्यत्र वेतनधान्ययोः संयोगः समवायः वा नास्ति। फलतः अत्र वेतनशब्दात् सप्तमी विभक्तिः न भवति, किन्तु हेतौ इति सूत्रेण हेतुतृतीया एव भवति। सम्प्रति सूत्रं वर्तते यस्य च भावेन भावलक्षणं, यस्य क्रिया क्रियान्तरं लक्ष्यते ततः सप्तमी स्यात्। गोषु दुह्यमानासु गतः। चतुष्पदमिदं विधिसूत्रं। यस्य इति षष्ठैकवचनान्तं, च इति अव्ययं, भावेन इति तृतीयैकवचनान्तं, भावलक्षणम् इति प्रथमैकवचनान्तं, भावस्य लक्षणं भावलक्षणं, षष्ठी तत्पुरुषसमासः, सप्तमी इति अनुवर्तते। यस्य क्रिया क्रियान्तरं ज्ञाप्यते तस्मात् सप्तमी विभक्तिः भवति इति सूत्रार्थः। यथा गोषु दुह्यमानासु गतः। देवदत्तः कदा गतः इति प्रश्ने उत्तरवाक्यमिदम्। अत्र देवदत्तस्य गमनकालः गोः दोहनकालेन ज्ञाप्यते। गोः दोहनक्रियया देवदत्तस्य गमनकालः ज्ञाप्यते, अतः गोः दोहनं ज्ञापकम् अर्थात् लक्षणं। देवदत्तस्य गमनं लक्ष्यं ज्ञाप्यं विद्यते।
गोः दोहनक्रियया देवदत्तस्य गमनकालः ज्ञाप्यते, अतः गोः दोहनं लक्षणं ज्ञापकं, देवदत्तस्य गमनं लक्ष्यं ज्ञाप्यं। तथा हि गोषु दुह्यमाना सुगतः इत्यस्य अर्थः गोः दोहनदशायां गतः। अत्र वार्तिकम् अर्हाणां कर्तृत्वे अनर्हाणाम् अकर्तृत्वे तद्वैपरीत्ये च येषां क्रियायां ये समुचिताः ते अर्हाः तेषां कर्तृत्वे विवक्षिते सति तत्र सप्तमी विभक्तिः भवति। यथा सत्सु तरत्सु असन्तः आसते, अपि च यस्यां क्रियायां येषां कर्तृत्वम् अनुचितं तेषाम् अकर्तृत्वे विवक्षिते सप्तमी विभक्तिः भवति। यथा असत्सु तिष्ठत्सु सन्तः तरन्ति इति उदाहरणानि। इदानीं सूत्रं षष्ठी चानादरे, अनादराधिक्ये भावलक्षणे षष्ठी सप्तम्यौ स्तः। रुदति रुदतो वा प्राव्राजीत्, रुदन्तं पुत्रादिकम् अनादृत्य संन्यस्तवान् इत्यर्थः। द्विपदमिदं विधिसूत्रं षष्ठी इति प्रथमैकवचनान्तं च इति अव्ययम्, अनादरे इति सप्तम्यैकवचनान्तं पदं। न आदरः अनादरः तस्मिन् अनादरे, नये तत्पुरुषसमासः। यस्य च भावेन भावलक्षणं सप्तमी इति अनुवर्तन्ते, यस्य क्रिया क्रियान्तरं लक्ष्यते ततः अनादरे गम्यमाने षष्ठी विभक्तिः भवति। चकारात् सप्तमी च। यथा रुदति रुदतः वा प्राव्राजीत्, रुदन्तं पुत्रादिकम् अनादृत्य संन्यस्तवान् इत्यर्थः। केवलं भावलक्षणे सप्तमी एव अनादराधिक्ये गम्यमाने षष्ठी अपि भवति इति फलितार्थः। सम्प्रति सूत्रं स्वामीश्वराधिपतिदायादसाक्षिप्रतिभूप्रसूतैश्च एतैः सप्तभिर्योगे षष्ठी सप्तम्यौ स्तः। षष्ठ्यामेव प्राप्तायां पाक्षिकसप्तम्यर्थं वचनं गवां गोषु वा स्वामी, गवां गोषु वा प्रसूतः, गा एवानुभवितुं जाते इत्यर्थः। द्विपदमिदं विधिसूत्रं स्वामीश्वराधिपतिदायादसाक्षिप्रतिभूप्रसूतैः इति तृतीया बहुवचनान्तं च इति अव्ययम्। स्वामी च ईश्वरश्च अधिपतिश्च दायादश्च साक्षी च प्रतिभूश्च प्रसूतश्च इति स्वामीश्वराधिपतिदायादसाक्षिप्रतिभूप्रसूताः। तैः स्वामीश्वराधिपतिदायादसाक्षिप्रतिभूप्रसूतैः इतरेतरयोगद्वन्द्वसमासः षष्ठी सप्तमी इति च अनुवर्तेते। स्वामिन् ईश्वर अधिपति दायाद साक्षिन् प्रतिभू प्रसूत इत्येतैः शब्दैः योगे षष्ठी सप्तमी च भवतः। संबंधार्थे षष्ठी स्वतः सिद्धा। पक्षे सप्तम्याः विधानम् अस्य सूत्रस्य फलं वर्तते। यथा गवां स्वामी गोषु स्वामी, गवां ईश्वरः गोषु ईश्वरः, गवां अधिपतिः गोषु अधिपतिः, गवां दायादः गोषु दायादः, गवां साक्षी गोषु साक्षी, गवां प्रतिभूः गोषु प्रतिभूः, गवां प्रसूतः गोषु प्रसूतः। आयुक्तकुशलाभ्यां च सेवायाम् आभ्यां योगे षष्ठी सप्तम्यौ स्तः। तात्पर्ये अर्थे आयुक्तो व्यापारितः, आयुक्तः कुशलो वा हरिपूजने हरिपूजनस्य वा। आसेवायां किम् आयुक्तो गौः शकटे ईषद्युक्त इत्यर्थः। त्रिपदमिदं विधिसूत्रम् आयुक्तकुशलाभ्यामिति तृतीयाद्विवचनान्तं च इति अव्ययम्। आसेवायामिति सप्तम्येकवचनान्तम्। आयुक्तश्च कुशलश्च आयुक्तकुशलौ, ताभ्याम् आयुक्तकुशलाभ्याम्। इतरेतरयोगद्वन्द्वसमासः षष्ठी सप्तमी इति अनुवर्तेते। प्रवर्तितार्थे आयुक्तकुशल इत्येताभ्यां शब्दाभ्यां योगे षष्ठी सप्तम्यौ विभक्ति भवतः। यथा आयुक्तः कुशलः हरिपूजने हरिपूजनस्य वा। आयुक्त शब्दस्य अर्थः प्रवर्तितः इति वर्तते। यदि सूत्रे आसेवायाम् इति न उच्येत तदा यत्र आयुक्त शब्दः व्यापारिते अर्थे नास्ति तत्रापि अनेन सूत्रेण षष्ठी सप्तमी उभे अपि विभक्ति स्याताम्। यथा आयुक्तः गौः शकटे इत्यत्र आङ् ईषदर्थे प्रयुक्तः। इत्थं च अत्र आयुक्त इत्यस्य अर्थः
ईषद्युक्तः भवति न तु व्यापारितः। अतः अत्र षष्ठी विभक्तिः न भवति। यतश्च निर्धारणं जातिगुणक्रियासंज्ञाभिः समुदायात् एकदेशस्य पृथक्करणं निर्धारणं यतः ततः षष्ठी सप्तम्यौ स्तः। नृणां नृषु वा द्विजः श्रेष्ठः, गवां गोषु वा कृष्णा बहुक्षीरा, गच्छतां गच्छत्सु वा धावन् शीघ्रः, छात्राणां छात्रेषु वा मैत्रः पटुः। द्विपदमिदं विधिसूत्रं यतः इति अव्ययं च इति अव्ययं निर्धारणमिति प्रथमैकवचनान्तं षष्ठी सप्तमी इति अनुवर्तेते। यस्मात् समुदायात् एकदेशस्य जातिगुणक्रियासंज्ञाभिः पृथक्करणं गम्यते तस्मात् षष्ठी सप्तम्यो विभक्ति भवतः। जात्या पृथक्करणे उदाहरणं नृणां द्विजः श्रेष्ठः, यद्वा नृषु द्विजः श्रेष्ठः। नृशब्दः मनुष्यसमुदाये वर्तते, तत्र द्विज इति जात्या पृथक्करणेन नृशब्दात् षष्ठी सप्तम्यौ भवतः। गुणेन पृथक्करणस्य उदाहरणं गवां गोषु वा कृष्णा बहुक्षीरा। क्रिया पृथक्करणस्य उदाहरणं गच्छतां गच्छत्सु वा धावन् शीघ्रः। संज्ञा पृथक्करणस्य उदाहरणं छात्राणां छात्रेषु वा मैत्रः पटुः। पंचमी विभक्ते विभागो विभक्तं निर्धार्यमाणस्य यत्र भेद एव तत्र पंचमी स्यात्। माथुराः पाटलिपुत्रकेभ्य आढ्यतराः। द्विपदमिदं विधिसूत्रं पंचमी इति प्रथमैकवचनान्तं विभक्ते इति सप्तम्यैकवचनान्तं पदं यतश्च निर्धारणम् इति अनुवर्तते। निर्धारणे निर्धारणावधिनिर्धार्यमाणयोः मध्ये सामान्येन अभेदः भवति, विशेषरूपेण च भेदः भवति। यथा गवां गोषु वा कृष्णा बहुक्षीरा इत्यत्र कृष्णा गौः अपि गौः वर्तते, अतः सामान्येन गोत्वधर्मेण कृष्णायाः गोः अन्याभ्यः गोभ्यः अभेदः वर्तते, किंच कृष्णात्वेन रूपेण विशेषेण भेदः वर्तते। यत्र निर्धार्यमाणस्य निर्धारणावधेश्च भेदः एव वर्तते न तु अभेदः तत्र पंचमी भवति। यथा माथुरेभ्यः पाटलिपुत्रकेभ्यः आढ्यतराः। अत्र माथुरेभ्यः पाटलिपुत्रकाणां सर्वथा भेदः वर्तते न तु कदापि अभेदः। अत्र माथुरेभ्यः पाटलिपुत्रकाणां सर्वथा भेदः एव वर्तते न केनापि रूपेण अभेदः। सम्प्रति सूत्रं साधुनिपुणाभ्याम् अर्चायां सप्तम्यप्रतेः। आभ्यां योगे सप्तमी स्यात् अर्चायां न तु प्रतेः प्रयोगे। मातरि साधुः निपुणो वा अर्चायां किं निपुणो राज्ञो भृत्यः। इह तत्त्वकथने तात्पर्यम्। अप्रत्यादिभिरिति वक्तव्यं। साधुर्निपुणो वा मातरं प्रति परि अनु वा। चतुष्पदमिदं विधिसूत्रं साधुनिपुणाभ्यामिति तृतीया द्विवचनान्तं, अर्चायामिति सप्तम्यैकवचनान्तं, सप्तमी इति प्रथमैकवचनान्तं, अप्रतेः इति षष्ठैकवचनान्तं पदम्। साधुश्च निपुणश्च साधुनिपुणौ ताभ्यां साधुनिपुणाभ्याम्। इतरेतर योगद्वन्द्व समासः। न प्रतिः अप्रतिः तस्य अप्रतेः नये तत्पुरुष समासः। अप्रत्यादिभिरिति वक्तव्यम् इति वार्तिकबलेन प्रति परि अनु एतैः अयोगे सति अर्चायाम् अर्थात् सत्कारे गम्यमाने साधुनिपुणशब्दाभ्यां योगे सप्तमी विभक्तिः भवति। यथा मातरि साधुः निपुणः वा। सूत्रे अर्चायाम् इति ग्रहणात् राज्ञः भृत्यः निपुणः इत्यत्र राजनशब्दात् सप्तमी विभक्तिः न भवति, यतो हि अत्र प्रशंसा नास्ति अपितु तत्त्वकथनमेव। प्रति परि अनुशब्दानां योगे तु लक्षणेत्थं भूताख्यानभागवीप्सासु प्रतिपर्यनवः इति सूत्रेण कर्मप्रवचनीसंज्ञायां द्वितीया विभक्तिः। अतः साधु निपुणः वा मातरं प्रति परि अनु वा इत्यत्र सप्तमी विभक्तिः न भवति। प्रसितोत्सुकाभ्यां तृतीया च आभ्यां योगे तृतीया स्यात् चात् सप्तमी। प्रसित उत्सुको वा हरिणा हरौ वा। त्रिपदमिदं विधिसूत्रं प्रसितोत्सुकाभ्यामिति तृतीया द्विवचनान्तं,
तृतीया इति प्रथमैकवचनान्तं च इति अव्ययम् प्रसितश्च उत्सुकश्च प्रसितोत्सुकौ ताभ्यां प्रसितोत्सुकाभ्याम् इतरेतरयोगद्वन्द्वसमासः सप्तमी इति अनुवर्तते। प्रसित उत्सुक इत्येताभ्यां शब्दाभ्यां योगे तृतीया विभक्तिः भवति। चकारात् सप्तमी अपि यथा प्रसितः उत्सुकः हरिणा हरौ वा नक्षत्रे च लुपि। नक्षत्रे प्रकृत्यर्थे यो लुप् संज्ञया लुप्यमानस्य प्रत्ययस्य अर्थः तत्र वर्तमानात् तृतीया सप्तम्यौ स्तः। अधिकरणे मूलेन आवाहयेत् देवीं श्रवणेन विसर्जयेत्। मूले श्रवणे इति वा लुपि किं पुष्ये शनिः। त्रिपदमिदं विधिसूत्रं नक्षत्रे इति सप्तम्येकवचनान्तं च इति अव्ययम् लुपि इति सप्तम्येकवचनान्तं तृतीया सप्तमी इति अनुवर्तेते। अत्र लुप् शब्देन लुप् संज्ञया लुप्त प्रत्ययार्थः विवक्षितः। लुबन्तात् नक्षत्रवाचिनः शब्दात् तृतीया सप्तम्यौ विभक्ति भवतः। अधिकरणे अर्थे इति सूत्रार्थः यथा मूलेन आवाहयेत् देवीं श्रवणेन विसर्जयेत्। पक्षे मूले श्रवणे वा नक्षत्रवाचिनः शब्दात् युक्ते काले अर्थे जायमानस्य प्रत्ययस्य लुपि एव तृतीया विभक्तिः भवति। अतः पुष्ये शनिः इत्यत्र तृतीया विभक्तिः न भवति। सम्प्रति पूर्णतां प्रयाति अयम् अष्टमः पाठः। अस्मिन् पाठे अस्माभिः षष्ठी विभक्तेः परिशिष्टः भागः पठितः। पुनश्च सप्तमी विभक्तिः अपि अधीता। तत्र आदौ अस्माभिः षष्ठी विभक्तेः परिशिष्टभागे न लोकाव्ययनिष्ठा खलर्थत्रिणाम् इति सूत्रम् अधीतम्। भवन्तः जानन्ति यत् कर्तृकर्मणोः कृति इति सूत्रं कृदन्तयोगे कर्तरि कर्मणि च षष्ठीं विभक्तिं विदधाति। न लोकाव्ययनिष्ठा इति सूत्रं तावत् कर्तृकर्मणोः कृति इति सूत्रस्य अपवादभूतं सूत्रं वर्तते। ल उ उक निष्ठा खलर्थ त्रिन् इत्येतेषां योगे कर्तृकर्मणोः कृति इति सूत्रेण या षष्ठी प्राप्ता सा निषिध्यते। अत्र अस्माभिः एतदपि ज्ञातं यत् त्रिन् इत्यनेन प्रत्याहारः गृह्यते। एवमेव अत्र अस्माभिः कतिचन वार्तिकानि अपि अधीतानि यथा कमेरनिषेधः द्विषः चतुर्वा। पुनश्च अस्माभिः षष्ठी विभक्तौ अवशिष्टानि सूत्राणि यथा अकेनोर्भविष्यद् आधमरण्ययोः कृत्यानां कर्तरि वा तुल्यार्थैरतुलोपमाभ्यां तृतीयानितरस्याम् एवमेव चतुर्थी चाशिष्यायुष्य मद्रभद्र कुशलसुखार्थहितैः इत्यादीनि अधीतानि। सप्तमी विभक्तौ तावत् अस्माभिः सर्वतः प्रथमम् अधिकरणसंज्ञा अधीता। अत्र अस्माभिः ज्ञातं यद् आधारः त्रिधा भवति। औपश्लेषिकः वैषयिकः अभिव्यापकश्च। अस्य त्रिविधस्यापि आधारस्य अस्माभिः उदाहरणानि ज्ञातानि। तत्र औपश्लेषिकः आधारः यथा कटे आस्ते। वैषयिकः आधारः यथा मोक्षे इच्छास्ति। अभिव्यापकः आधारः यथा सर्वस्मिन् आत्मास्ति। तिलेषु तैलं दन्निघृतम्। अपि च अस्माभिः सप्तमी विभक्तौ कतिचन वार्तिकानि अपि अधीतानि यथा तस्य इन विषयस्य कर्मणि उपसंख्यानं साधु असाधु प्रयोगे च निमित्तात् कर्मयोगे अस्माभिः एकम् उदाहरणं श्लोकमाध्यमेन अधीतं। तच्च उदाहरणं वर्तते चर्मणि दीपिनं हन्ति दन्तयोर्हन्ति कुञ्जरं केशेषु चमरीं हन्ति सीम्नि पुष्कलको हतः। ततः परमस्माभिः यस्य च भावेन भावलक्षणम् इति सूत्रं सव्याख्यानमधीतं। पुनश्च षष्ठी चानादरे इति सूत्रम् अधीत्य अवशिष्टानि सप्तमी विधायकानि सूत्राणि अस्माभिः पठितानि। मन्ये अस्य पाठस्य स्वाध्यायेन भवन्तः एतान् विषयान् हृदयङ्गमान् करिष्यन्ति। धन्यवादाः। नमस्काराः।